हरी ओम ओम गणानांत्वा गणपति गुं हवामहे प्रियाणांत्वा प्रियापति गुं हवामहे निधीनांत्वा निधिपति गुं हवामहे वसो मम आहम जानि गर्भाधमा त्वमजासि गर्भाधमा ॐ गायत्री दृष्टुब् जागत्यानुष्टुब् पङ्क्त्या साह बृहत्युष्णीहा काकुपसूचीभिः शम्यन्तु त्व ॐ द्विपादाजाश्चतुःपादा स्त्रीपादाजाश्च खट्पादाः बिच्छन्दाजाश्च सच्छन्दाः शुचिभिः शम्यन्तु त्व ॐ साहसतो माः सह छन्दसा वृताः सह प्रमा रेखायाः सप्ता दैव्याः पूर्वेखां पन्था मानुदृश्या धीरा अन्वाले वीरे रथ्यो नारशमीना ॐ जज्जाग्रतो दूरामुदैति दैवन्तादु सुपतस्या ताथैवैति दूरङ्गमं ज्योतिखां ज्योतिरेकान्तान्मे मनः शिवसङ्कल्पामस्तु ॐ जेना कर्माण्यापसो मानिखिनो जदने कृणावन्ति विद्धे खुधीराः जादा पूर्वं जक्षामन्ताः प्रजानान्तान्मे मनाः शिवसङ्कल्पामस्तु ॐ जत्प्रज्ञानामूत चेतो घृतिश्चाजयोतिरन्तरामृतं प्रजासु जस्मान्ना रीते किञ्चन कर्म क्रियते तान्मे मनाः शिवसङ्कल्पामस्तु ॐ जेनेधं भूतं भुवनं वाविख्यत्परिगृहीतामामृतेना सर्वां मा जेना जग्न्यस्तायते सप्ताहूता तन्मे मनाः शिवसङ्कल्पामस्तु ॐ जस्मिन्रिचाः सामा जज्जुं गुङ्खि जस्मिन् प्रातिष्ठिता रथना बाविवाराः जस्मिंश्चितगुं सर्वामोतं प्रजानान्तन्मे मनाः शिवसङ्कल्पामस्तु ॐ सुखाराथिरश्वानिवाजन्मानुखियानि नियतेभिशुभिर्बाजिन इव हृत्प्रातिष्ठन् जादाजिरन् जाविष्ठन् तन्मे मनाः शिवसङ्कल्पामस्तु हरिः ॐ मा